महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः संस्तुतं च रमामन्दिरं देवनादापदाहं भजे राधिकावल्लभं कृष्णचन्द्रं रसं वेदवेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नम् चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रं यशोदादिसंलालितं पूर्णकामं दृशोरं जनं प्राकृतस्थस्वरूपम् दिनान्ते समायान्तमेकान्तभक्त्यै भजे राधिकावल्लभं कृष्णचन्द्रं कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तः स्थितस्वीयसम्यग्दसादं पुनस्तत्र सत्कृतैकान्तलीलं भजे राधिका वल्लभं कृष्णचन्द्रं गृहे गोपिकाभिर्दुते चौर्यकाले तदीक्ष्णोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रं लसत्कास्तु भव्याप्तवक्षः प्रदेशम् महावैजयन्ती लसत्पादयुग्मं सुकस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रं गवां दोहने दृष्टराजा राधामखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मासि सैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अथ कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कथायः स्वसंसार दुःखादिरिक्तं प्रयात्येद विष्णोः पदं निर्भयं तत् इति श्री रघुनाथाय कृतं श्रीकृष्णचन्द्राष्टकं सम्पूर्णम्।